श्रीगुरुभ्यो नमः। यावत्थापिरनुद्धेव कविदोक्तिविरन्वहं हृदिनसन्निधत्तां सा सूक्तिधेनुः सरस्वती। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। श्रीगुरुभ्यो नमः। श्रीशङ्कराचार्याणां भगवत्पादानां तपोभूमौ उभयेषां जगद्गुरूणाम् आशीर्वादेन एतमाने अस्मिन् केन्द्रीयसंस्कृतविश्वविद्यालयस्य राजीव गान्धी परिसरे अद्यारभ्य अखिलभारतीयः एकमासात्मकः आवासीयः द्वैतवेदान्तविद्याशाखीयः शास्त्रप्रशिक्षणवर्गः प्रवर्तते। तस्यास्य कार्यक्रमस्य उद्घाटनकार्यक्रमे अस्माभिः मुख्य अभ्यासकत्वेन दिक्सूचिभाषणार्थं एवमेव विशिष्टव्याख्यानार्थं सम्प्रार्थिताः सन्तः अन्तर्जालमाध्यमेन समागताः वर्तन्ते। नानाशास्त्रनरीक्ष्णाः ऋषितुल्याः आचार्याः मणिद्राविडशास्त्रिवर्याः एवमेव अद्यतनकार्यक्रमस्य अध्यक्षं निर्वोढुं समागताः सन्ति। अस्माकं परिसरस्य निदेशकाः आचार्याः हंसधरछावर्याः अद्यतनकार्यक्रमस्य विशिष्टातिथिरूपेण समागताः सन्ति। डॉक्टर पी.आर. वासुदेवन वर्याः मद्रास् संस्कृतमहाविद्यालयस्य सहायकाचार्याः एवमेव अस्माकम् अद्वैतवेदान्त विद्याशाखायाः समन्वयकाः अस्य वर्गस्य मुख्य संयोजकाश्च वर्तन्ते आचार्याः गणेशेश्वरभट्टवर्याः एवमेव नानाराज्येभ्यः समागताः प्रतिभागिनः। एतेभ्यः सर्वेभ्योऽपि अहम् आदौ स्वागतं व्याहरामि। अस्य कार्यक्रमस्य निर्विघ्नपरिसमाप्तये तत्र लौकिकं मङ्गलम् आचरितुं प्रार्थ्यते। तदनन्तरार्थ एकलव्यपरिसरस्य अद्वैतवेदान्तविभाग छात्रान् दीपश्री नाथः। मोदकं सदा मुक्तिसाधकं कलाधरावतं सतं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भवेततं नताशुभाशुनाशकं नमामि तं विनायकम्। न पेतरातिभीकरं न बोधितार्कभास्मरं न मत्सुरारिनिर्जरं न काधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। जय गणेश जय गणेश जय गणेश पाहि मां। जय गणेश जय गणेश जय गणेश रक्ष मां। जय गणेश जय गणेश जय गणेश पाहि मां। जय गणेश जय गणेश जय गणेश रक्ष मां। दीपश्रीनाथाय साधुवादाः। अधुना अद्वैतवेदान्त विद्याशाखायाः समन्वयकाः एवमेव अद्य शास्त्रप्रशिक्षणवर्गस्य मुख्यसंयोजकाः आचार्याः गणेशेश्वरभट्टाः सम्प्रार्थ्यन्ते। ततः प्राक् सर्वानहम् अनुरुन्धे यत् अस्य शास्त्रप्रशिक्षणवर्गस्य दीपप्रज्वालनपुरस्सरम् उद्घाटनं विदधतु इति। सर्वान् अनुरुन्धे यत् आचार्याः हंसधरछावर्याः एवमेव पी.आर. वासुदेवन वर्याः एवमेव आचार्याः गणेशेश्वरभट्टवर्याः स्वजातवेदो अघ्नन्निरतिम्मः स्वशोकश्च मह्यमावह जीवनं च दिशो दिश खद्मेन सुतथागाये अस्मान् विश्वानि देव वचनानि विद्वान् योऽस्मत्कारणमेनः भूयिष्ठां ते नमः विद्मः।
धन्यवादाः। अधुना आचार्याः गणेशीश्वरभट्टाः सम्प्रार्थ्यन्ते सर्वेभ्यः स्वागतं व्याहर्तुम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे परम्पराम्। दक्षिणाम्नाय श्रीं शारदापीठाधीश्वराणां जगद्गुरूणां श्री श्री भारतीतीर्थ महास्वामिनां चरणकमलयोः साष्टाङ्गप्रणामान् समर्प्य तत्करकमलसञ्जातानां जगद्गुरूणां श्री विशेखरभारती महास्वामिनां चरणकमलयोः सभक्तिश्रद्धं प्रणामान् समर्पयामि। प्रेमान्याः अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतयः माननीयाः विद्वद्गौरवीयाः आचार्याः श्रीनिवासवरखेडी महाभागाः, अस्माकं परिसरस्य निदेशकाः आचार्याः हंसधर झा महाभागाः, अस्माकम् अद्यतन कार्यशालायाः उद्घाटनसमारोहे आभासीय माध्यमेन सम्प्राप्ताः आचार्याः महामहोपाध्यायाः पंडित मंडनायमानाः आचार्याः मणिद्राविडशास्त्री महाभागाः एवं अस्यां कार्यशालायां उद्बोधकत्वेन समागताः विशिष्टातिथयः विद्वांसः PR वासुदेवन महाभागाः एवं नानाराज्येभ्यः आगताः छात्राः अन्तर्जालीय माध्यमेन अत्र संयोजिताः सर्वेपि वेदान्तार्थजिज्ञासवः। जानन्ति भवन्तः परशिव परावतारभूतैः श्री शङ्करभगवत्पादैः अत्र शृङ्गगिरौ दक्षिणाम्नाय शारदापीठं संस्थाप्य तत्र पीठाध्यक्षरूपेण शिष्यधौरेयाः श्री सुरेश्वराचार्याः प्रथमपीठाधिपरूपेण संस्थापिता इति। शृङ्गगिरौ तत्र प्रकृतेः स्वभावात् शङ्करभगवत्पादानाम् अनुग्रहेण शास्त्राणाम् अध्ययनम् अध्यापनं वेदान्तविद्यायाः प्रसारः एतत् सर्वं परिपुष्टं वर्तते। अत एव अस्माकं परिसरस्य स्थापना वर्षादारभ्य अद्वैत वेदांत विद्याशाखा कार्यं करोति। जगद्गुरूणाम् अनुग्रहेण अयं परिसरः अयम् अद्वैत वेदांत विभागः एतद्वयमपि समधिवर्तते इति अस्माकं वयं सौभाग्यस्य विषयः। एतत् सर्वं विचिन्त्य एव अस्माकं विश्वविद्यालयस्य कुलपतयः आचार्याः श्रीनिवासवरखेडी महाभागाः शास्त्रप्रशिक्षणवर्गे अस्मिन् वेदांत विद्याशाखायाः ग्रन्थस्य कार्यशाला शृङ्गगिरिपरिसरे भवतु। अत्र इदं कार्यं सुष्ठुरूपेण प्रचलिष्यति इति अस्माकं परिसरे इदम् अस्माकं कृते दायित्वं दत्तवन्तः। तत्र शास्त्रपोषकमण्डल्याः निर्णयानुसारेण अद्वैतब्रह्मसिद्धिः इति ग्रन्थः कार्यशालायाः पाठ्यमानग्रन्थरूपेण निवेशितः अस्ति। तस्यास्य प्रशिक्षणवर्गस्य इदानीम् आपराणिकसत्रे अस्माभिः सम्प्रार्थिताः आचार्याः मणिद्राविडशास्त्री महाभागाः, तेषां परिचयः मया नैव कार्यते, कर्तुं न शक्यते। नैव कार्यते कुतः यतः संस्कृतलोकस्य शास्त्रप्रपञ्चस्य शिशुरपि जानाति आचार्याः मणिद्राविडशास्त्रिणः के इति। अतः यथा न्यायशास्त्रे उच्यते धूमः इत्युक्तौ वह्निः इत्येव स्मृतिपथम् आयाति, तद्वत् वेदान्तशास्त्रम् इत्युक्तौ झटिति स्मरणम् आयाति आचार्याः मणिद्राविडशास्त्री महाभागाः। अस्माकं सौभाग्यमिदं ते अस्माकं प्रार्थनाम् अङ्गीकृत्य अत्र सम्प्राप्ताः सन्ति। अहं सर्वादौ जगद्गुरूणां चरणकमलयोः प्रणामान् समर्प्य विश्वविद्यालयस्य कुलपतिं नत्वा आचार्य मणिशास्त्रिणां कृते अस्माकं परिसरपक्षतः इत एव आभासीयमाध्यमेन हार्दिकं स्वागतं व्याहरामि। आचार्याः प्रणामाः, स्वागतम्। एवमेव अस्मिन् कार्यक्रमे उपस्थिताः अस्माकं परिसरस्य निदेशकाः हंसधर झा महाभागाः, ते अस्माकम् अद्य कार्यक्रमे अध्यक्षरूपेण तिष्ठन्ति। तेषां कृतेपि अहं स्वागतं व्याहरामि।
तत्र पुष्पगुच्छं प्रदाय तेषां स्वागतं योजयन्तु इति अहम् अस्य वर्गस्य सहसंयोजकान् विश्वनाथ हेगडे महोदयान् सम्प्राप्ते। आचार्येभ्यः स्वागतम्। एवमेव अस्मिन् कार्यक्रमे मद्रपुरी संस्कृत विद्यालयात् समागताः नैकशास्त्रेषु प्रवीणाः, तेषां पाण्डित्यं कथं वर्तते, तेषां पाठनशैली कथं वर्तते, एतत् सर्वम् अचिरादेव वयम् अत्रैव द्रक्ष्यामः। विद्वांसः वासुदेवन महाभागाः तेपि अत्र सभायां समुपस्थिताः सन्ति, विशिष्टातिथिरूपेण अत्र भागं गृह्णन्तः सन्ति। तेभ्यः अपि अहं स्वागतं व्याहरामि। अस्माकं स्वागतद्योतकं पुष्पं प्रदाय भवन्तः विश्वनाथ हेगडे महोदयाः तेभ्यः स्वागतं व्याहरन्तु इति अहं निवेदयामि। वासुदेवन महोदयेभ्यः स्वागतम्। एवम् अस्माकं वर्गे नानाराज्येभ्यः प्रतिभागिनः समागताः सन्ति। सर्वेषां परिचयोऽपि एतावता न जातः, जायमानः अस्ति। क्रमेण परिचयं वयं प्राप्स्यामः। भवतां उत्साहं दृष्ट्वा अस्माकमपि उत्साहः वर्धमानः अस्ति। तथा भवन्तः सुदूरात् समागताः, भवतां कृते अहं हृदयेन स्वागतं व्याहरामि। एवम् अस्मिन् कार्यक्रमे इदानीं वर्णः शान्तः वर्तते, सिंहगुरुवर्णः एव भवति। कदाचित् ईदृशी स्थितिर्भविष्यति, यत्रापि कठोराणि इति मृदूनि कुस्मानि इति रीत्या सहसा अकस्मात् महता वेगेन वृष्टिरायाति, अनन्तरं शान्तः शान्तास्मितः ऋषशृङ्गः अनुगृह्णाति, सर्वं शान्तं भवति। अतः इदानीं वरुणोऽपि शान्तः वर्तते, अस्माकं कार्यक्रमः निर्विघ्नतया प्रचलति इति अस्माकं विश्वासः वर्धते। पुनः अतः अत्र व्यवस्थायाः सर्वत्र कारणीभूताः सन्ति अस्माकं परिसरस्य तान्त्रिक सहायकरूपेण स्थिताः संयुक्ताः महाभागाः। संयुक्तया वयं सर्वे बहुत्र विद्यमानाः संयुक्ताः संयोजिताश्च स्मः। तस्याः कृते एवम् अस्माकं छात्रः मञ्जुनाथः वर्तते आचार्यकक्षायाः, तस्य कृते एवं सर्वेभ्यः विशिष्य अस्माकं संयोजकाः ये विश्वनाथ हेगडे महोदयाः सन्ति, शास्त्रेषु पाठने एवं तान्त्रिकविद्यासु च निपुणाः सन्ति। एतेभ्यः सर्वेभ्योऽपि अहं स्वागतं व्याहरामि। पुनरेकवारम् आचार्येभ्यः मुनिशास्त्रिवर्येभ्यः अहं प्रणामाञ्जलिं निवेद्य विरमामि। सर्वेभ्यः स्वागतं व्याहृतवद्भ्यः। अस्य शास्त्रप्रशिक्षणवर्गस्य मुख्यसंयोजकेभ्यः आचार्येभ्यः गणेशेश्वरभट्टवर्येभ्यः तत्र पुष्पगुच्छं प्रदाय स्वागतं व्याहरन्तु इति अहं परिसरस्य प्राचार्यान् सम्प्रार्थये। करताडनपुरस्सरं तेभ्यः स्वागतं व्याहरामः। यतः येषां परिश्रमेणैव अयं शास्त्रप्रशिक्षणवर्गः सुचारुरूपेण अत्र व्यवस्थापितो वर्तते, अग्रे च प्रवर्तते। अधुना अस्य कार्यक्रमस्य मुख्यः घट्टः वर्तते यत् अस्माकं तत्र प्रार्थनां स्वीकृत्य अङ्गीकृत्य आचार्यैः मणिद्राविडशास्त्रिवर्यैः अत्र समागतं वर्तते। ते बहु कालात् प्रतीक्षमाणाः वर्तन्ते। तत्र केनचित् कारणेन विलम्बः जातः, तदर्थमहं क्षमां याचे। तान् अहं समनुरुन्धे यत् भवतां दिक्सूचिभाषणपुरस्सरम् एवमेव विशिष्टव्याख्यानेन च अस्मान् सर्वान् अनुगृह्णन्तु इति। श्री गुरुभ्यो नमः। मम वाणी श्रूयते वा? गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। प्रतिध्वनिः कश्चन श्रूयते इति भाति। अत्रापि श्रूयते अधिकः।
केन्द्रीय संस्कृत विश्वविद्यालयस्य त्रिषु परिसरेषु युगपदेव शास्त्रप्रशिक्षणवर्गः प्रचलति इति महान् सन्तोषः। तत्रापि विशिष्य राजीव गांधी परिसरे वेदान्तशास्त्रस्य प्रशिक्षणम् आरभ्यते। एकमासव्यापी इदं प्रशिक्षणम्। अत्र उपस्थितान् परिसरस्य प्राचार्यान् एवं ये विद्वांसः अध्यापकाः सन्ति तानपि सर्वान् सादरम् अभिनन्द्य यत्किञ्चित् मया अद्वैत ब्रह्मसिद्धिः इति विषये निरूपयितुं इष्यते। वेदान्तशास्त्रे बहवः ग्रन्थाः अस्माभिः पठनीयाः सन्ति। ते ग्रन्थाः बहुधा अस्माभिः विभक्तुं शक्यन्ते। प्रस्थानत्रय विभागः एकः वर्तते। पुनश्च प्रकरणग्रन्थाः इति कश्चित् विभागः अस्ति। वादग्रन्थाः इति अपरः विभागः अस्ति। प्रस्थानत्रयम् इति यदा उच्यते तदा तत्र उपनिषदः, ब्रह्मसूत्राणि, भगवद्गीता च इति एतान् ग्रन्थान् आधारीकृत्य ये ग्रन्थाः व्याख्यानरूपाः आगताः सन्ति तेषां परिगणनं भवति। प्रस्थानत्रय भाष्यं भगवद्भिः शङ्करभगवत्पादैः कृतम् इति प्रसिद्धमेव वर्तते। प्रकरणग्रन्थाः अपि अनेके अस्माभिः अवलोक्यन्ते, पठ्यन्ते। वेदान्तपरिभाषा इति प्रकरणग्रन्थः प्रप्रथमं वेदान्तार्थजिज्ञासुभिः पठ्यते, प्रसिद्धमस्ति इदम्। सिद्धान्तबिन्दुः इति मधुसूदनसरस्वतीस्वामिपादैर्विरचितः भगवत्पादीय दशश्लोकी व्याख्यानरूपः कश्चित् ग्रन्थः, सोऽपि प्रकरणग्रन्थः। एवं स्थिते वादग्रन्थः इति कश्चित् विभागः परिचयम् अर्हति। यत्र अद्वैतसिद्धान्तम् असहमानाः परमतबद्धादराः अद्वैतसिद्धान्तसिद्धप्रक्रियायाम् आक्षेपम् उद्भावयन्ति, तेषाम् आक्षेपाणां समाधानार्थमेव ये ग्रन्थाः विरचिताः तादृशाः ग्रन्थाः उच्यन्ते वादग्रन्थाः इति। प्रकरणग्रन्थेषु, भाष्यग्रन्थेषु, प्रस्थानत्रयग्रन्थेष्वपि परमतबद्धादरैः कृतानां बहूनाम् आक्षेपाणां समाधानि लभ्यन्ते। भगवत्पादीय भाष्यपर्यालोचनेनापि अस्माभिः इदम् अवगन्तुं शक्यते यद् बहवः आक्षेपाः वस्तुतः अद्वैतसिद्धान्तप्रक्रियायां नैव लगन्ति। आपाततः ते आक्षेपाः परैरुद्भाविताः सन्तः ये सामान्यजनाः सन्ति तेषां मनसि अद्वैतसिद्धान्तं प्रति कञ्चन क्षोभमुत्पादयन्ति इति दृश्यते। तर्हि
ये आक्षेपाः प्रागेव प्रस्थानत्रयभाष्यव्याख्यानादिषु निराकृताः, ये च आक्षेपाः प्रकरणग्रन्थे प्रवेशवेलायामेव अस्माभिः निराकृताः, तेषाम् आक्षेपाणां पुनः उद्भावनं वा पुनः समाधानं वा यद्यपि नापेक्ष्यते इति कृत्वा वादग्रन्थानां प्रवृत्तिः कुतः इति प्रश्नः भवति। एवम् अस्ति। अहं तु एवं चिन्तयामि, यदा एते ग्रन्थाः प्रसिद्धाः सञ्जाताः ततः परम् आक्षेप्तारः अपि स्वकीयम् आक्षेपं परिष्कृत्य उपस्थापयितुं प्रयत्नं कृतवन्तः। यया रीत्या प्राक्तनग्रन्थेषु आक्षेपाणां निरसनं दृश्यते, ते आक्षेपाः तद्भिन्नाः अपि अधिकाः आक्षेपाः यदा नूतनेन प्रकारेण अन्यया रीत्या उद्भाव्यन्ते, तदा तेषाम् आक्षेपाणां समाधानार्थं पुनः ग्रन्थान्तरस्य अपेक्षा जायते। एवं स्थिते उदाहरणार्थम् अहं वदामि, अद्वैतसिद्धान्तस्य उपरि प्रायः एकस्य सिद्धान्तस्य इति न, अद्वैतसिद्धान्तप्रक्रियासु प्रायशः बहूनां विषयाणाम् उपरि आक्षेपाः विशिष्टाद्वैतिपक्षतः द्वैतिपक्षतश्च समुद्भूताः। येषाम् आक्षेपाणां समाधानार्थं नृसिंहाश्रमस्वामी प्रभृतयः अद्वैतदीपिकादीन् ग्रन्थान् विरचयामासुः। परन्तु ते ग्रन्थाः कीदृशाः इत्युक्ते, केवलं वादिनिराकरणार्थम् आक्षेपनिराकरणार्थमेव प्रवृत्ताः इति न, स्वसिद्धान्तख्यापनस्य प्राधान्यं वर्तते इति कृत्वा स्वसिद्धान्तनिरूपणावसरे प्रसंगात् परकृताक्षेपाणाम् उद्भावनं कृत्वा तन्निरासप्रकारमपि ते ग्रन्थकाराः प्रदर्शितवन्तः। परन्तु यदा मधुसूदनसरस्वतीस्वामिपादाः अद्वैतसिद्धिं विरचितवन्तः, तदा तु अन्या गतिः। अयं तु ग्रन्थः न्यायामृतग्रन्थस्य उत्तरदानार्थमेव रचितः मधुसूदनसरस्वतीस्वामिपादैः। न्यायामृतग्रन्थः कीदृशः इत्युक्ते, न्यायामृतग्रन्थः द्वैतसिद्धान्तपरः, विशिष्य अद्वैतसिद्धान्तखण्डनार्थं विरचितः अस्ति व्यासतीर्थपादैः। परिच्छेदचतुष्टयात्मकः। एतस्य ग्रन्थस्य यया रीत्या तैः खण्डनं कृतं, तयैव रीत्या खण्डनानाम् उत्तराणि वक्तुं मधुसूदनसरस्वतीस्वामिपादैः अद्वैतसिद्धिग्रन्थः विरचितः। परन्तु एकः विशेषः अस्ति, अद्वैतसिद्धिग्रन्थे तैः प्रतिज्ञातं बोधाय वादिविजयाय च सत्वराणाम् अद्वैतसिद्धिरियमस्तु मुदे बुधानाम्। स्वसिद्धान्तस्य बोधः आवश्यकः, परसिद्धान्तखण्डनमात्रम् अत्र लक्ष्यं नास्ति, परसिद्धान्तखण्डनमपि ज्ञातव्यमस्ति इति एतदर्थं तैः अद्वैतसिद्धिग्रन्थः विरचितः। अद्वैतसिद्धिग्रन्थस्य उपरि पुनः न्यायामृतव्याख्यानव्याजेन तरङ्गिण्यादिग्रन्थकाराः पुनः न्यायामृतं समर्थयितुम् अद्वैतसिद्ध्युक्तदूषणानि उद्धर्तुञ्च प्रयासान् विहितवन्तः। तर्हि इतः परं ये आक्षेपाः न्यायामृते सिद्धाः, तेषाम् आक्षेपाणां पुनरुज्जीवनं जातम् इति कृत्वा
तेषां पुनः परिहारार्थम् अद्वैतसिद्धिव्याख्यानव्याजेन ब्रह्मानन्दसरस्वतीस्वामिपादैः गुरुचन्द्रिका लघुचन्द्रिका इति व्याख्यानद्वयप्रणयनेन तेषाम् आक्षेपाणां समाधानं कृतम्। गुरुचन्द्रिकायां तु अनुवादपुरस्सरं परमतखण्डनं दृश्यते। लघुचन्द्रिकायां तु अद्वैतसिद्धिग्रन्थस्य व्याख्यानमेव तथा कृतं येन परकीयः आक्षेपः तत्र न संगतो भवति इति स्वयम् अवगन्तुं शक्यते। इयं रीतिः ब्रह्मानन्दसरस्वतीस्वामिपादैः तत्र आश्रिता अस्ति। तदुपरि अपि ये आक्षेपाः पश्चात् समुद्भूताः तेषाम् आक्षेपाणां समाधानार्थमपि अनेके ग्रन्थाः विद्वद्भिः विरचिताः प्रसन्ते। विठ्ठलेशोपाध्यायी अस्ति। पुनश्च न्यायभास्करः इति एकः ग्रन्थः अस्ति, अनन्ताचार्यविरचितः ग्रन्थः। उपाधिवादभागः यः वर्तते लघुचन्द्रिकायाः, तस्य खण्डनं न्यायभास्करकारैः न्यायभास्कराख्ये ग्रन्थे कृतमस्ति। एतस्य न्यायभास्करग्रन्थस्य उत्तरदानार्थं 4 ग्रन्थाः समुद्भूताः। तत्र एकः ग्रन्थः अपूर्णः, पक्षतावच्छेदकविचारपर्यन्तं तत्रापि ईषदूनमेव उपलभ्यते। सः ग्रन्थः लक्ष्मीनृसिंहशास्त्रिभिः विरचितः, कुणिगल् लक्ष्मीनृसिंहशास्त्रिभिः। सः ग्रन्थः वाणीविलासमुद्रणालये प्रकाशितः अस्ति। पुनश्च अपरः ग्रन्थः रामसुब्रह्मण्यशास्त्रिभिः विरचितः न्यायभास्करखण्डनम् इति नाम्ना मुद्रितः अस्ति। सः अतीव संक्षिप्तः परन्तु प्रायेण पूर्णः वर्तते। तृतीयः मन्नार्गुडि राजुशास्त्रिभिः त्यागराजमखीन्द्रैः विरचितः। सः न्यायेन्दुशेखरः इति नाम्ना वर्तते। पूर्वार्धभागः साक्षात् मन्नार्गुडि शास्त्रिपादैरेव विरचितः। उत्तरार्धं तु तस्य तदीयप्रधानशिष्यैः हरिहरशास्त्रिभिः विरचितः अस्ति। परिष्कारप्रधानः अयं ग्रन्थः अस्ति। एवं रीत्या यदा वादग्रन्थस्य परम्परा प्रचलति तदा एतेषां ग्रन्थानां इदानीं न्यायभास्करग्रन्थस्य वा तत् खण्डनग्रन्थस्य वा ग्रहणे अस्माकं परिष्काररीतिः महती अपेक्षिता वर्तते। तत्र इदानीं प्रथमतः बोधपाठनार्थं सः ग्रन्थः स्थापयितुमपि शक्यते। अतीव क्लिष्टाः एते ग्रन्थाः भवन्ति। परन्तु अस्माकम् इदानीं स्वीकृतः यः ग्रन्थः अस्ति अद्वैतब्रह्मसिद्धिः इति ग्रन्थः, अयं वादग्रन्थपरम्परायाम् आगच्छति। इतः प्राक् यावन्तः आक्षेपाः तत्र तत्र मतानुसारिभिः उद्भाविताः सन्ति अद्वैतसिद्धान्ते, सर्वेषाम् आक्षेपाणाम् एतस्मिन् ग्रन्थे समाधानं लभ्यते। अयम् अद्वैतब्रह्मसिद्धिग्रन्थः सदानन्द काश्मीरक सदानन्द महोदयेन रचितः अस्ति। सदानन्दयतिः वा अन्यो वा इति मम संशयः वर्तते। यतः सदानन्दनामानः बहवः ग्रन्थकाराः आसन्। वेदान्तसारः इति एकः ग्रन्थः अस्ति, सदानन्दयतिविरचितः। अन्यः अपि सदानन्द, परन्तु तत्र गुरोर्नाम भिन्नम् अस्ति इति कृत्वैव सदानन्दाः एते भिन्नाः इति ज्ञायन्ते। अद्वैतसिद्धिसिद्धान्तसारः इति एकः ग्रन्थः अस्ति। स तु इदानीं एकेन सदानन्दयतिना विरचितः अस्ति। सः भवति अपरः सदानन्दः। अद्वैतब्रह्मसिद्धिकारस्तु सदानन्दः ब्रह्मानन्दसरस्वती शिष्यः इति आत्मानम् उल्लिखति। अत एव अयं सदानन्दः अन्यः इति भाति। अस्य स्वरूपप्रकाशः, स्वरूपानुसन्धानम् इत्यादि ग्रन्थाः अपि
वर्तन्ते, इदानीं प्रकाशिताः सन्ति। अनेन इदमपि ज्ञातुम् एकः विषयः अत्र एवं लिखितः अस्ति, अयं ग्रन्थः अद्वैतसिद्ध्यादिग्रन्थप्रादुर्भावात् पश्चादागतः अस्ति। अद्वैतसिद्धिग्रन्थकाले तु सिद्धिग्रन्थाः चत्वारः आसन् इति अद्वैतसिद्धौ उल्लेखात् अवगम्यते। सिद्धीनाम् इष्टनैष्कर्म्य ब्रह्मगानाम् इयं चिरात् अद्वैतसिद्धिरधुना चतुर्थी समजायते। अद्वैतसिद्धेः प्राक् ब्रह्मसिद्धिः, नैष्कर्म्यसिद्धिः, इष्टसिद्धिः इति सिद्धिग्रन्थाः त्रयः आसन्। मधुसूदनसरस्वतीस्वामिपादैः विरचितः अद्वैतसिद्धिग्रन्थः चतुर्थः सिद्धिग्रन्थो जातः आसीत्। परन्तु ततः परमपि स्वाराज्यसिद्धिः इति एकः अतीव समीचीनः ग्रन्थः आगतः। अहं चिन्तयामि ततोपि ऊर्ध्वम् अथवा तत्समकाले वा अद्वैतब्रह्मसिद्धिः इति अयमपि ग्रन्थः उद्भूतः स्यात्। अहं विशिष्य ग्रन्थकर्तॄणां परिचयविषये अथवा तेषां किं कीदृशः कालः, कः पूर्वकालः, पश्चात्कालः इत्यादि विषये तथा न विशिष्य वक्तुं शक्नोमि। परन्तु मम एवं भाति अयं ग्रन्थः पश्चात्तनः वर्तते। अत्र कः विशेषः इत्युक्ते सामान्यतः वादग्रन्थेषु परैः उद्भावितानाम् आक्षेपाणां समाधानं भवति। परन्तु परमतं तस्मिन् विषये कीदृशम् इति अस्माभिः न ज्ञातुं शक्यते। परन्तु अद्वैतब्रह्मसिद्धिग्रन्थे परमतमपि सम्यक् निरूप्य पुनश्च तदुद्भावित आक्षेपाणाम् अद्वैतसिद्धान्ते अवकाशो नास्ति इति निरूप्यते, अद्वैतसिद्धान्तश्च प्रतिष्ठाप्यते। परमतनिरूपणावसरे प्रायः प्रामाणिकग्रन्थान्, तत्तदीयप्रामाणिकग्रन्थान् आधारीकृत्यैव तन्मतं संक्षेपेण निरूप्यते। आस्तिकदर्शनानां नास्तिकदर्शनानाम् उभयेषाम् अपि अत्र प्रामाणिकं ज्ञानं सम्पादयितुं शक्यते पूर्वपक्षग्रन्थपठनेन। एवं स्थिते अयं ग्रन्थः पूर्वपक्षमपि ज्ञापयति, पुनश्च तैः अद्वैतसिद्धान्ते उद्भावितानां दोषाणां परिहारमपि कथयति। विशिष्य एते न्यायशास्त्रे कृतभूरिपरिश्रमाः इति तु ज्ञायते। अद्वैतसिद्धिब्रह्मानन्दीयान्तग्रन्थानामपि सम्यक् वेदितारः भवन्ति, एतस्य ग्रन्थस्य कर्तारः इति अस्माभिः ग्रन्थपठनावसरे अनुभवितुं शक्यते। यतः ततोपि उपरि ये आक्षेपाः उद्भाविताः सन्ति, तेषाम् आक्षेपाणां सरलं समाधानम् अत्र लभ्यते। एवं परिष्काराः अतिदीर्घाः न भवन्ति, अतिस्वल्पाः लघवः परिष्काराः अत्र भवन्ति। ते च परिष्काराः तादृशाः भवन्ति येन परेषाम् आक्षेपाणां समाधानम् अस्माभिः सम्यक् ज्ञातुं शक्यते। अनेकत्र एतद्ग्रन्थकारैः किं कृतमस्ति इत्युक्ते प्रसङ्गात् परमतस्य उपन्यासं कृत्वा तन्निरासव्याजेन स्वकीयसिद्धान्तोऽपि एकत्रैव सर्वः प्रदर्शितः अस्ति। अस्मिन् ग्रन्थे वस्तुतः चत्वारः मुद्गरप्रहाराभिधेयाः परिच्छेदाः सन्ति। मुद्गरप्रहारः इति एभिः परिच्छेदस्य नाम कृतमस्ति, एकैकस्यापि परिच्छेदः। यत्र वयम् अन्ये एवं परिच्छेदः, प्रथमपरिच्छेदः, द्वितीयपरिच्छेदः इति उच्यते, तथा अद्वैतब्रह्मसिद्धिग्रन्थे प्रथमः मुद्गरप्रहारः, द्वितीयः मुद्गरप्रहारः एवं नाम कृतमस्ति। तेन ज्ञायते परमतनिराकरणप्रधानः अयं ग्रन्थः इति। तत्र प्रथमे
मुद्गरप्रहारे अस्माभिः किं किम् अवगन्तुं शक्यते इत्युक्ते वस्तुतः तत्र आरम्भस्तु जातः देहस्य यत् स्वरूपमस्ति तद्विषये आरम्भः, परन्तु तद् सः आरम्भः कुत्र कियद्दूरं गच्छति इत्युक्ते जगत् सृष्टिपर्यन्तं गच्छति। परमाणुवादः, वादे कथं जगत् सृष्टिप्रक्रिया वर्तते, एवं सांख्याभिमतप्रक्रिया कथं वर्तते, बौद्धाभिमतप्रक्रिया कथं वर्तते, सत्कार्यवादः असत्कार्यवादः, एतेषां सर्वेषामपि क्रमशः अत्र उपस्थाप्य निराकरणं विद्यते। यथा अस्माकं भाष्ये द्वितीयाध्यायस्य द्वितीयपादे परमतनिराकरणं वर्तते, तत्र परमतम् उपस्थाप्य तदीयप्रक्रियाखण्डनं भवति। तद्वदेव ततोपि समीचीनया रीत्या पश्चात् अपि यः कश्चन तदीयमते परिष्कारः जातश्चेत् तमपि परिष्कारं संयोज्य पूर्वपक्षस्य उपस्थापनं कृत्वा ततः तन्निराकरणप्रकारः कीदृशः इति अत्र सम्यक् निरूपितं वर्तते। एतस्य ग्रन्थस्य द्वितीये मुद्गरप्रहारे जीवस्वरूपनिरूपणं वर्तते। प्रथमपरिच्छेदे परिच्छेदः इति न, मुद्गरप्रहारे यद्यपि एतादृशसृष्टिप्रक्रिया निरूपयितुम् इष्टा वर्तते, वस्तुतः कीदृशी वेदान्ताभिमता सृष्टिप्रक्रिया सा एव सिद्धान्तीकरणीया इति अस्ति ग्रन्थकर्तुः आशयः। तत् प्रसंगेन मोक्षसाधनम् इत्यादिकं सर्वमपि अत्र निरूपितमस्ति। तथापि एतदुपरि जीवतत्त्वं निरूपयितुमेव द्वितीयः मुद्गरप्रहारः आगतः अस्ति। तत्र जीवस्य स्वरूपं किमर्थं निरूप्यते इत्युक्ते कस्य मते जीवस्य स्वरूपं कीदृशमस्ति। एकैकस्य मतस्य उपस्थापनपुरस्सरं तत्र दोषप्रदर्शनेन तत् निरासेन अन्ततः वेदान्ताभिमतं स्वरूपं निरूप्यते। वेदान्ती एव अत्र सर्वत्रापि खण्डनं करोति, अन्ये पूर्वपक्षिणः भवन्ति। अनन्तरं गुरुस्वरूपनिरूपणं नाम ईश्वरस्वरूपनिरूपणं तदपि कीदृशं स्यात् इति बहुधा विचार्य तृतीये मुद्गरप्रहारे तस्य निरूपणं वर्तते। चतुर्थे मुद्गरप्रहारे मीमांसकाभिमत आक्षेपाणां सांख्यपातञ्जलादि मतानुसारिभिः कृतानाम् आत्मनिरूपणानाञ्च खण्डनपुरस्सरम् अन्ततः वेदान्तसिद्धान्तः प्रतिष्ठापितः वर्तते। एवम् अस्मिन् ग्रन्थे विशिष्टा रचना वर्तते। 4 परिच्छेदाः इति यदा उच्यते तदा शारीरकमीमांसाशास्त्रे यथा 4 अध्यायाः सन्ति, तत्र प्रथमतः समन्वयः नाम स्वकीयसिद्धान्तनिरूपणं, पश्चात् विरोधपरिहारः, पश्चात् साधनं, पश्चात् फलम् इति अस्ति। परन्तु अत्र तादृशप्रकारः न दृश्यते। समग्रः अयं प्रकारः प्रथमपरिच्छेदे सूचितः सङ्गृहीतः, यतः अयं वादग्रन्थकोटो आगच्छति इति कृत्वा सर्वोऽप्यंशः प्रथमतः एव सङ्गृहीतः। पुनश्च तदीयम् एकैकमंशं स्वीकृत्य द्वितीय-तृतीय-चतुर्थाः मुद्गरप्रहाराः अत्र कृताः सन्ति, विरचिताः सन्ति। अनया रीत्या अयं ग्रन्थः अनेकधा व्युत्पत्त्याधायको वर्तते इति मया दृष्टम्। इतः प्राक् अस्मिन् शास्त्रार्थप्रशिक्षणवर्गे कश्चन प्रसिद्धः ग्रन्थः अध्यापनीयः इति निर्धारितमासीत्, परन्तु प्रसिद्धग्रन्थाध्ययनापेक्षया अप्रसिद्धग्रन्थानां दर्शने विद्यार्थिनामपि जामितायाः अभावः, उत्साहाधिक्यं, पुनश्च प्रज्ञाभिवृद्धिः स्यात् इत्यालोच्य अन्यत्र यः पाठ्यक्रमे न निर्धारितः अस्ति तादृशः ग्रन्थः कश्चन पाठनीयः इति सूचना आगता। मम सकाशे यदा अयं विषयः आगतः तदा मया उक्तं तर्हि
अयमेकः ग्रन्थः अस्ति, समीचीनः ग्रन्थः। सिद्धान्तः सम्यक् प्रकाशितो वर्तते, परमतखण्डनमपि सम्यक् अत्र ज्ञातुं शक्यते। परकीयसिद्धान्तः यथावदत्र अनूदितो वर्तते, पुनश्च अनेकैः न्यायसिद्धान्तैः स्वसिद्धान्तः परिष्कृतो वर्तते इत्यपि अत्र दृष्टम्। अतः अयं ग्रन्थः समीचीनः, पाठयितुं स्थापनीयः इति मया उक्तम्। एवञ्च अद्वैतब्रह्मसिद्धिग्रन्थस्य अत्र 30 दिनात्मकः अयं प्रशिक्षणवर्गः भवति। अहं चिन्तयामि समग्रस्य अस्य ग्रन्थस्य पाठनं तु पन्थिशः कर्तुं न शक्येत इत्येव भवेत्, यतः ग्रन्थे कश्चन अंशः विस्तृतः वर्तते, अतः तस्य पाठने किञ्चित् समयः अपेक्षितो भवेत्। तथापि यावान् अपि अस्य ग्रन्थस्य अंशः अस्माभिः गृहीतो भवति, तावता अंशेन अपि नूतनाः विषयाः बहवः ज्ञातुं शक्यन्ते इति मम विश्वासः। प्रथमः मुद्गरप्रहारः यः अस्ति, तत्रैव बहवः विषयाः आगताः। अत्र सिद्धान्तः नास्ति इति न चिन्तनीयं, समग्रसिद्धान्तः अद्वैतसिद्धान्तः अत्रैव आनीतः ग्रन्थकारैः। अतः सोपि एकः अंशः स्वविषये समग्रः सम्पूर्णः इत्येव भाति। इतोपि द्वितीयतृतीयादि मुद्गरप्रहारेष्वपि यदि पाठनं सम्यक् भवति, तस्य अवकाशः लभ्यते, तर्हि विद्यार्थिनाम् अयं लाभः इत्येव अहं चिन्तयामि। एवञ्च एतस्मिन् अद्वैतब्रह्मसिद्धिग्रन्थस्य प्रशिक्षणवर्गे अनेके महान्तः विद्वांसः विद्यार्थिनां पाठनं करिष्यन्ति। एवञ्च विद्यार्थिनाम् अयं समीचीनः अवसरः यत् नूतनग्रन्थानाम् अपि अद्वैतसिद्धान्तप्रतिपादनशैली कीदृशी अस्ति इति ज्ञातुम् अयम् अवसरः। अतः अस्य अवसरस्य लाभः तेषां वर्तते। एतादृशशास्त्रप्रशिक्षणवर्गेण सर्वेषां विद्यार्थिनां शास्त्रार्थज्ञानकौशलं वर्धयन् केन्द्रीयसंस्कृतविश्वविद्यालयः वस्तुतः प्रशंसनीयं कार्यं करोति। एतादृशे कार्ये किञ्चित् परिचयदानार्थं माम् आहूय अवकाशं कल्पितवद्भ्यः गणेश ईश्वरभट्ट प्रभृतिभ्यः विद्वद्वर्येभ्यः अहं स्वकीयां कृतज्ञतां प्रकाश्य सर्वान् नमस्कृत्य विरमामि। आचार्यः वैत्रागणशास्त्रिवर्यः अद्वैतब्रह्मसिद्धिग्रन्थस्य परिचयप्रदानानन्तरं विशेषव्याख्यानं दत्तं सन्ति। वस्तुतः अस्मिन् शास्त्रप्रशिक्षणवर्गे कः ग्रन्थः स्थापनीयः इति तत्र विश्वविद्यालयेन आचार्याः पृष्टाश्च तदानीं तैरेव अयं ग्रन्थः सूचितः इत्यतः महान् उपकारः सञ्जातः। यतः अयं च ग्रन्थः अत्यन्तं विशेषः, तत् कुतः इति इदानीमेव आचार्यैः प्रकाशितं वर्तते। किञ्च अयं च ग्रन्थः कुत्रापि तत्र पाठ्यते नास्ति, कुत्रापि विश्वविद्यालये वा क्वापि न पाठ्यते इति कृत्वा तादृशः अपरिचितः कश्चन ग्रन्थः, मुख्यः ग्रन्थः अस्माभिः तत् परम् एकमासात्मककालं यावत् अस्माभिः अत्र पठ्यते इत्यतः वयं सर्वेपि तत्र आत्मानं धन्यं मन्यामहे। आचार्यैः अत्र समयं दत्त्वा यद्यपि ते अत्यन्तं व्यस्ताः, तथापि अस्मान् अनुगृहीतुं ते अत्र आगत्य विशिष्टं व्याख्यानं ते अधुः इति कृत्वा ते अस्मान् अनुगृहीषुः इत्यतः तेभ्यः सप्रणति अहं परिसरस्य पक्षतः अस्माकं शास्त्रप्रशिक्षणवर्गस्य समितिपक्षतश्च वयं कार्तज्ञं निवेदयामः। आचार्येभ्यः पुनः पुनः धन्यवादाः समर्पयन्ते। अधुना अस्मिन् कार्यक्रमे विशिष्टातिथिरूपेण अस्माभिः सम्प्राप्ताः सन्ति आचार्याः
PR वासुदेवन वर्याः मद्रपुरीस्थ संस्कृत महाविद्यालये एते सहायकाचार्यरूपेण कार्यरताः सन्ति। अग्रे एते अद्वैतब्रह्मसिद्धिग्रन्थस्य व्याख्यानमपि करिष्यन्ति। तथा च एकमासात्मक शास्त्रप्रशिक्षणवर्गस्य प्रथमं दिनम् इदमस्ति। अस्य सत्रस्य अनन्तरं साक्षादेव तत्र डॉक्टर PR वासुदेवनवर्याः ग्रन्थस्य आरम्भं करिष्यन्ति। अस्मिन् शास्त्रप्रशिक्षणवर्गे 15 विद्वांसः समागत्य अध्यापयन्ति, विशिष्टव्याख्यानं च प्रयच्छन्ति। विशिष्टः अयम् अवसरः वर्तते। तादृशे अवसरेऽस्मिन् विशिष्टातिथिरूपेण समागताः डॉक्टर PR वासुदेवनवर्याः सम्प्रार्थ्यन्ते, अस्मान् उद्बोधयन्ति। श्री गुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं कर्मालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अच्छस्फटिकसच्छाय तनुरादृतकच्छपि वाचामधीश्वरी देवी वाचमिच्छां प्रयच्छति। अस्मिन् शुभे सन्दर्भे केन्द्रीय संस्कृत विश्वविद्यालयेन अस्मिन् राजीव गांधी परिसरे तपोभूमौ कञ्चन वेदान्तग्रन्थम् अधिकृत्य, तदपि अस्माभिः एतावता अदृष्टपूर्वः कश्चन ग्रन्थः, तं ग्रन्थम् अधिकृत्य एतादृशः एकः प्रशिक्षणवर्गः, एकमासात्मकः प्रशिक्षणवर्गः प्रचाल्यते इति तत्रापि अस्माकमपि किञ्चित् दायित्वम् आगतम् इति अत्यन्तं सन्तोषम् अनुभवामि। अस्मिन् कार्यक्रमे समवेताः आसन् अस्माकं गुरवः अद्वैतवाददिग्गजाः, येषां चरणकमलयोः उषित्वा ईशदिव शास्त्राध्ययनं कर्तुं भागधेयम् अस्माभिः प्राप्तम्। ते शास्त्रिचरणाः अस्मान् इदानीम् उद्बोधितवन्तः। एवं अत्रत्य परिसरस्य निदेशकाः हंसधर झा महोदयाः, एवं अद्वैत वेदांत विद्याशाखायाः समन्वयकाः गणेशीश्वरभट्ट महोदयाः, एवं मित्रमणयः विश्वनाथ महोदयाः, एवं अस्य कार्यक्रमस्य लाभार्थिनः छात्राः, तान् सर्वानपि यथायोग्यम् अभिनन्द्य च किञ्चिदिव छात्रोद्बोधनं कर्तव्यमिति विचार्यते। अस्मिंश्च अयं च कार्यक्रमः एकमासव्यापी कार्यक्रमः भूयसा धनव्ययेन केन्द्रीय संस्कृत विद्वत्कुलपतीनां कृतभूरिपरिश्रमाणां श्री श्रीनिवास वर्खेडि महोदयानां औदार्येण प्रतिभाविलास विजृम्भणेन वा अयं कार्यक्रमः प्रचाल्यते छात्रेषु शास्त्राणां बोधनाय। सन्दर्भः एकमासं यावत् सन्दर्भः यः छात्रैः उपलब्धः इदानीं वर्तते, तेषां सदुपयोगः कर्तव्यः इत्येव मे मनीषा। यतः इतः परम् इदानीम् अहं दिनचतुष्टयं तिष्ठामि, इतः परम् अस्माकं गुरवः आचार्याः एवं सुहृदः अन्ये च आचार्याः अत्र समायान्ति, येन विदुषां कुम्भः एव अत्र भवति। तेन सर्वेपि छात्राः एतत् शास्त्राध्ययनेन अवश्यम् आगृह्णामि। कश्चन वैदेशिकः पण्डितः सामान्य मेधावी जनः पृष्टः आसीत् केनचित्, अयम् अतिशयः भवद्भिः कस्मिन्नपि विषये अस्तु, यस्मिन् कस्मिंश्चित् विषये अयम् अतिशयः भवद्भिः कथं प्राप्तः? साधारणः जनः वर्तते भवान्, अयम् अतिशयः भवद्भिः कथं प्राप्तः इति केनचित् पृष्टे अयं वैदेशिकः पण्डितः उक्तवान्। तदिदम् इदानीम् अहं स्मरामि, छात्रोद्बोधनार्थं स्मरामि। वर्क एवरी वेकिंग अवर इति सः उक्तवान्। वर्क एवरी वेकिंग अवर, जागरणकालं यद्यत् तत्र तत्र परिश्रमः इति सः उत्तरत्वेन। भवताम् एकस्मिन् दिने यावान् कालः
निद्रायां व्यस्तश्चेदपि दशहोरापर्यन्तकालः निद्रायां गतश्चेदपि अस्माकं हस्ते एकस्मिन् दिने 14 होरात्मकः कालः पुनरवशिष्टः वर्तते। 10 होरापर्यन्तं निद्रायाः अपेक्षा नास्ति, सा उपदेशः इति न गृह्यता। तथापि अत्यधिकतया 10 होरापर्यन्तकालः निद्रायां व्यतीतश्चेदपि भवतां हस्ते पुनः 14 होरात्मकः कालः एकस्मिन् दिने वर्तते। तस्मिन् जागरणे काले भवद्भिः प्रयासः कर्तव्यः, यत्नः कर्तव्यः, प्रयत्नः, प्रकृष्टः यत्नः कर्तव्यः इति सः पण्डितः उक्तवान्। तद्वदेव कृतभूरिपरिश्रमः इति पदं साधूकर्तुम् अस्माभिः छात्रैः भवद्भिः सर्वैरपि यत्नः कर्तव्यः। अस्माभिरपि यत्नः क्रियते यथा योग्यं। यथा अस्माकमपि कार्याणि सन्ति, बहूनि कार्याणि सन्ति, तानि कार्याणि किञ्चित् दिनचतुष्टयं यावत् दूरे संस्थाप्य अस्माभिः भवदर्थम् आगता स्मः वयम्। इतोपि अस्माकं गुरवः अन्ये च अध्यापकाः आगच्छन्ति, अतः तेषां सर्वेषामपि आगमनेन भवताम् अत्यन्तं लाभः सञ्जातः स्यात् यथा तथा भवद्भिः एकमासपर्यन्तं व्यवहारः कर्तव्यः इति उपदेशस्य सारः। अतः एतादृश भूयसा धनव्ययेन भूयसा परिश्रमेण च क्रियमाणः अयं कार्यक्रमः अत्यन्तं लाभान्वितः स्यात्। अग्रे च प्रतिवर्षम् अयं कार्यक्रमः प्रचाल्यते। गतवर्षेपि प्रायः अहं स्मरामि गुरुवायूर्परिसरे अयं कार्यक्रमः प्रचालितः, इदानीं शृङ्गगिरिपरिसरे आगतः इति स्मरामि। तर्हि प्रतिवर्षम् एकैकस्य नूतनस्य ग्रन्थस्य आविष्कारे क्रियमाणे कश्चन व्युत्पत्तिविशेषः 5 वा 6 वा 10 वा वर्षेषु भवतां सर्वेषामपि भवति। पुनः यः अध्यापकः आगत्य पाठयति तेन पाठयितुमेव शक्यते। परिश्रमस्तु भवदधीन एव अस्ति खलु। अतः परिश्रमे न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। तर्हि परिश्रमस्तु भवदधीन एव अस्ति। भवद्भिः परिश्रमे कृते एव अस्माभिरपि क्रियमाणं कृत्यं सार्थकं स्यात् इति अस्मिन् कार्यक्रमे समवेताः अस्य परिसरस्य निदेशकाः हंसधः छावर्याः, एवं कार्यक्रमस्य समन्वयकाः गणेशेश्वरभट्टाः, विश्वनाथ हेगडे वर्याः, ते सर्वेपि अस्य कार्यक्रमस्य निर्वाहार्थं स्वकीयं सर्वमपि कार्यं विरहय्य अत्र उपस्थिताः सन्ति। अतः तेषां सर्वेषामपि कृते भवद्भिः क्रियमाणस्य यत्नस्य किञ्चित् तेषां हृदये किञ्चित् स्फुरणं यदि आगतं तर्हि वयं सर्वेपि सन्तुष्यामः इत्यपि बोधयामि। एवम् अयं कार्यक्रमस्तु प्रायः नूतनस्य कस्यचित् ग्रन्थस्य निदेशेनैव अथवा आज्ञया एव कस्यचित् नूतनस्य ग्रन्थस्य पाठः अस्तु, येन अस्मिन् नूतने ग्रन्थे स्वीकृते ये अध्यापकाः सन्ति वयं तेषामपि कश्चन लाभो भवति। येन एतद्व्याजेन अन्यथा तु अस्माभिः अयं ग्रन्थः न समन्वितः स्यात्। एतद्व्याजेन एतादृशः शास्त्रप्रशिक्षणवर्गः कश्चन अस्ति, तेन समन्वित्य गन्तव्यं छात्रेषु इति केनचित् एतद्व्याजेन अस्माकमपि तस्मिन् ग्रन्थे परिश्रमो भवति, छात्राणामपि तस्मिन् ग्रन्थे परिश्रमो भवति। अयं च ग्रन्थः किञ्चिदिव विस्तृतः स्यात्, नानाजनेषु गच्छेत् अयं ग्रन्थः इत्यपि आशया अस्माकं विद्वत्कुलपतीनां धुरन्धराणां श्रीनिवासवर्खेडि महोदयानाम् आज्ञया अयं ग्रन्थः स्वीकृतः। तेषां प्रतिभाविलासनिगरूपणमेव इदं सर्वं जायमानमस्ति इत्यपि विनिवेदयामि। अतः छात्राणाम् उद्बोधनं नाम उक्तरीत्या यदा यदा जागरणं तदा तदा परिश्रमः इति ध्येयवाक्यं मनसि कृत्य एकमासपर्यन्तं यदा इदानीन्तनकालेषु पूर्वं यदा गुरुचरणाः पठन्ति स्म ते वदन्ति स्म, गुरुचरणाः यदा पठन्ति स्म तदानीं विक्षेपसामग्र्यः न सन्ति, विक्षेपस्य सामग्र्यः न सन्ति। इदानीं प्रतिदिशं विक्षेपसामग्र्यः एव सन्ति इत्यस्याम् अवस्थायां पठनं तु क्लिष्टमस्ति इति जानामि। तथापि ततः सर्वतोपि इन्द्रियाणि निगृह्य विक्षेपसामग्रीतः इन्द्रियाणि निगृह्य, विक्षेपसामग्री का इति मया वक्तव्यं नास्ति, ज्ञायते एव। अतः ततः इन्द्रियाणि निगृह्य यदा यदा जागरणं तदा तदा परिश्रमः इति ध्येयवाक्यं मनसि कृत्य यदि एकमासपर्यन्तकालः एतदर्थं यदि ग्रन्थार्थं यदि विनियुक्तः स्यात्, येन पङ्क्तिषु श्रद्धया ग्रन्थस्य अर्थं तैः गुरुचरणैः प्रातः उक्तरीत्या पङ्क्त्यर्थपुरस्सरं ग्रन्थार्थः ज्ञातव्यः इति
तेषां मनीषा वर्तते। ग्रन्थार्थस्तु पृथगपि ज्ञातुं शक्यते, ग्रन्थस्य अर्थः अयमेव इति उच्यते चेदपि ज्ञातुं शक्यते। किन्तु अयं यः ग्रन्थस्य अर्थः सः अस्मात् पङ्क्तितः कथं लब्धः इत्यपि अंशं मनसि निधाय पङ्क्तिषु श्रद्धाम् आसाद्य ततस्ततः पङ्क्तितः तान् अर्थान् गृहीत्वा यदि वयम् अग्रे गच्छेम तर्हि एवमेव यदि प्रशिक्षणवर्गेषु भवतां श्रद्धया उन्मुखता स्यात् तर्हि वर्षत्रये वर्षचतुष्टये क्रमेण शास्त्रेषु अभिरुचिः व्युत्पत्तिविशेषश्च वर्धते इत्यत्र नास्ति संशीतिलेशोऽपि। अतः तथा यथोक्तरीत्या एकमासपर्यन्तम् अस्मिन् ग्रन्थे एव आत्मनः विनिमयं कृत्वा अग्रे शास्त्राणि अधीत्य अग्रे व्युत्पत्तिविशेषान् आसादयन्तु इति सम्प्रार्थ्य सर्वेषामपि कृते धन्यवादान् वितीर्य अस्मिन् कार्यक्रमे ममापि किञ्चित् भागग्रहणं जातम् इति आत्मानं धन्यं मन्ये। तेन च महान् लाभोऽपि सम्पन्नः येन एतद् व्याजेन तस्मिन् ग्रन्थेऽपि कश्चन परिश्रमो जातः। एतद्द्वारा आसुप्तेरामृते कालं नयेत् वेदान्तचिन्तया इति वयं वदामः। तर्हि आमृते कालं येन केनचित् यस्मिन् कस्मिंश्चित् ग्रन्थे परिश्रमं कृत्वा यदा गच्छामः तदानीम् अयं ग्रन्थः पुरतः आगतः तर्हि तस्मिन्नपि ग्रन्थे किञ्चित् कालं व्यापारार्थं समयो लब्धः इत्यपि भागधेयं मन्ये। अतः यथा योग्यं सर्वानपि अभिनन्द्य च किञ्चिदिव यदुक्तं तद् गुरूणाम् अनुग्रहेण उक्तम् इत्यपि मनसि संस्मृत्य सर्वेषामपि विशिष्टः प्रयत्नः स्यात् अस्मिन् ग्रन्थे इत्यपि आशास्य विरमामः। धन्यवादः। अत्यन्तं समीचीनतया अस्माकं प्रतिभागिनः ये वर्तन्ते तान् ते प्रेरितवन्तः सन्ति। प्रेरणादायी वचोभिः ते अस्मान् सर्वानपि अनुगृहीतवन्तः सन्ति। पी.आर्. वासुदेवन् वर्याः तेषां नाम्न्येव पी.आर्. अस्ति। पी.आर्. इति यदा प्रेरणा इति लिख्यते बरः मध्ये तदानीं पी.आर्. इत्येव प्रथमम् आयाति, तस्यैव शार्ट् रूपमस्ति इति मम मन्ये। तथा 30 दिनपर्यन्तं कथम् अस्माभिर्भाव्यमिति तैः अत्यन्तं सुन्दररूपेण कथितमस्ति। अतः तेभ्यः डॉक्टर पी.आर्. वासुदेवन् वर्येभ्यः अहं धन्यवादान् व्याहरामि। इदानीं अस्य सत्रस्य अध्यक्षवर्यान् सम्प्रार्थये अस्माकं परिसरस्य निर्देशकवर्यान् आचार्यान् हंसधरझावर्यान् स्वाध्यक्षे वचोभिः अस्मान् अनुगृह्णन्तु इति। ॐ यं शैवासमुपासते शिवेति ब्रह्मेति वेदान्तिनो बद्धा बुद्धिते प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैनशास्त्ररता कर्मेति मीमांसकाः सोऽयं वो विदधाद्वाञ्छितफलं त्रैलोक्यनाथो हरिः शारदा शरणं भोजवदनाम्बुजे सर्वदा सर्वास्माकं सन्निधिं प्रिया सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। मान्यमान्याः अस्य अत्यन्तं महत्वपूर्ण कार्यक्रमस्य मूलपुरुषाः अस्माकं श्रद्धेयाः कुलपतयः आचार्याः श्रीनिवास वर्खेड़ी महाशयाः तथा च अस्य विद्यमानकार्यक्रमस्य प्रथमसत्रस्य प्रमुखाः पूर्णपुरुषाः ऋषिकल्पाः अस्माकं मध्ये आभासीयपटलेन विराजिताः आचार्यप्रवणाः मणिद्राविडशास्त्रिपादाः पुनश्च अस्य कार्यक्रमस्य विशिष्टातिथयः डॉक्टर पी.आर्. वासुदेवन् महाशयाः कार्यक्रमस्य परिसरेऽत्र मुख्यभूताः आचार्याः गणेश ईश्वर भट्ट महोदयाः तथा च अत्यन्तं सहायकाः विद्वांसः डॉक्टर विश्वनाथ
हेगड़े महोदयाः कक्षायां विराजमानाः प्रियांशः छात्राः छात्र्यश्च वस्तुतः कालोऽयम् अत्यन्तं महत्वपूर्णः पूर्णमयश्च यतः शास्त्रेषु वेदान्तशास्त्रम् अत्यन्तं विशिष्य भारतीयसंस्कृतौ अत्यन्तं महत्त्वं भजते। पूर्णमयं शास्त्रमिदं वेदान्तविद्याशाखा तत्सम्बन्धि प्रशिक्षणवर्गः अस्ति। तत्रापि विशिष्य अद्वैत ब्रह्म सिद्धि ग्रंथ विषयमाश्रित्य प्रशिक्षणवर्गः प्रचलितोऽस्ति। अस्माकं सौभाग्यं यत् एवं भूताः ऋषिकल्पाः आचार्य मणिद्राविड शास्त्रीपादाः अस्माभिः सम्प्राप्ताः सन्ति। नूनमेव अस्माकं समेषाम् अस्माकं छात्राणाम् अस्माकं विदुषां च कृते पुण्यफलं तेषां वचनं तेषां मुखात् शास्त्रम् अस्माभिः श्रूयते श्रोष्यते। इतोपि एतेषाम् अनुग्रह भाषणं शास्त्रीय भाषणं व्याख्यानं भविता। अतः भवन्तः पुण्यशालिनः सन्ति। समयस्य इदानीम् अस्माकं सारस्वतातिथिः भवन्तः प्रेरिताः। समयस्य वस्तुतः सदुपयोगः कर्तव्यः भवद्भिः। ततः सर्वेपि स्वं स्वं गृहं त्यक्त्वा अत्र आगताः सन्ति। नूनमेव बहूनां गृहे परिवारे नैकविधानि कार्याणि भवन्ति। सर्वाणि कार्याणि त्यक्त्वा भवन्तः अत्र आगताः सन्ति। अतः एव अत्यन्तं परिश्रमेण समयस्य सदुपयोगः कर्तव्यः। तत्र प्रवासः तु कष्टकरः भवत्येव। तथापि अस्माकं कुलपतिवर्याणां तथा अनुग्रहः अस्ति अस्माकं छात्राणाम् उपरि अस्माकम् उपरि। वारं वारं ते आदिशन्ति तत् किमपि काठिन्यं न स्यात् अस्माकं छात्राणां प्रतिभागिनां तथा व्यवस्था कर्तव्या। अत एव वयं भाग्यशालिनः स्मः। अस्माकं कुलपतयः वारं वारं प्रेरयन्ति तथा विधाः विद्वांसः आगच्छेयुः। तेषामपि सम्माननं भवेत्, छात्राणामपि आदरः भवेत्, भोजनादि व्यवस्था सर्वमपि सुव्यवस्थितं भवेत्। तथा यथाशक्यम् अस्माभिः तथैव क्रियते। तथापि प्रवासे तु कष्टं भवत्येव। अतएव तथा कष्टेनैव किमपि प्राप्तुं शक्यते। केवलं सुखेन किमपि न प्राप्यते। अतः भवन्तः श्रद्धया मनोयोगेन अत्र शास्त्रस्य अध्ययने दत्तावधानाः भवन्तु। तत्र अस्मिन् क्रमे अस्माकं ये श्रद्धेयाः आचार्याः आभासीय पटले संसक्ताः सन्ति, समुपस्थिताः सन्ति। आचार्यप्रवराः मणिद्राविड शास्त्रीपादाः तेषां चरणकमलयोः हृदयेन सश्रद्धया प्रणम्य तथा च अत्र ये अस्माकं युवविद्वांसः समागताः सन्ति आगन्तारः सन्ति तेषां समेषां कृते तथा च अस्माकं ये मित्राणि सन्ति अत्रत्याः विभागीयाः वेदान्तविद्याशाखीयाः विद्वांसः तथा च अस्माकं ये कर्म अस्मिन् कर्मणि सहायकाः सन्ति संयुक्ता प्रभृतयः पुनश्च भवन्तः छात्राः प्रियांशः तेषां सर्वेषां कृते
सादरम् अभिवादनं व्याहृत्य विरमामि। विस्तरामि। अस्माकं परिसरस्य निदेशकवर्येभ्यः अहं धन्यवादान् व्याहरामि। अधुना धन्यवादसमर्पणस्यैव अवसरः। वस्तुतः अयं परिसरः येषाम् अनुग्रहेण प्रवर्तते, येषां सङ्कल्पविशेषेण च स्थापितः एधमानश्च वर्तते, तादृशेभ्यः उभयेषां जगद्गुरूणां तत्र अनुग्रहेणैव अयं परिसरः प्रवर्तते इत्यतः तेभ्यः अहम् आदौ प्रणतिपुरस्सरं धन्यवादान् व्याहरामि। एवमेव एतादृशशास्त्रप्रशिक्षणवर्गः एकमासात्मकः कार्यक्रमः तत्र सञ्चालनीयश्चेत् तत्र बहुविधसौविध्यमपेक्षते। न केवलं तत् धनमपेक्षते, जनाः अपेक्षन्ते, सर्वमपेक्षते। तादृशं सर्वमपि परिकल्प्य छात्रहिताय एतादृशशास्त्रप्रशिक्षणवर्गः अत्र प्रवर्तमानः वर्तते। तस्य च पृष्ठभागे अस्माकं कुलपतीनां महान् सङ्कल्पविशेषः अस्ति। अतः तेषां कृपाविशेषेणैव एतादृशकार्यक्रमाः प्रवर्तमानाः सर्वदा भवन्ति अस्माकं विश्वविद्यालये। एतादृशः अवसरः तैः तत्र दत्तः इत्यतः वयं सर्वेषां पक्षतः तेषां कृते धन्यवादान् व्याहरामः। एवमेव अद्यतनकार्यक्रमे मुख्य अभ्यागतरूपेण समागत्य विशिष्टं व्याख्यानम् अदुः आचार्याः मणिद्राविडशास्त्रिवर्याः तेषां चरणारविन्दयोरपि अहं सप्रणति कार्तज्ञकुसुमानि समर्पयामि। अद्यतन कार्यक्रमस्य आध्यक्षं निर्मितवन्तः, एवमेव अध्यक्षवचोभिः अस्मान् अनुगृहीतवन्तः। अस्य शास्त्रप्रशिक्षणवर्गस्य मुख्यनिर्देशकाः अपि ते एव सन्ति। यत्किञ्चित् कार्यं भवतु अस्मान् ते मार्गदर्शनपुरस्सरम् अनुग्रहीष्यन्ति, अत्यन्तं सरलाः। यत्किञ्चित् वयं तत्र निर्भीताः सन्तः वयं तान् तत्र प्रष्टुं शक्नुमः, एवं भवेत् अथवा एवं कर्तुं शक्यते वा इति। ते अत्यन्तम् आनन्देन तादृशव्यवस्थां परिकल्पयन्ति, मार्गान् दिशन्ति। तादृशाः निदेशकाः आचार्याः हंसधरझावर्याः तेभ्यः फलप्रदानपुरस्सरं धन्यकार्तज्ञं निवेदयन्तु इति अहम् आचार्य गणेशईश्वरभट्टवर्यान् सम्प्रार्थये। करताडनपुरस्सरं तेभ्यः धन्यवादाः। एवमेव अद्यतनकार्यक्रमे विशिष्टातिथिरूपेण समागत्य तत्र विशिष्टातिथिभाषणेन अस्मान् अनुगृहीषु डॉक्टर पी.आर. वासुदेवन वर्याः तेभ्यः फलप्रदानपुरस्सरं धन्यकार्तज्ञं निवेदयन्तु इति आचार्यान् गणेशईश्वरभट्टवर्यान् सम्प्रार्थये। किञ्च अस्य शास्त्रप्रशिक्षणवर्गस्य मुख्य संयोजकाः सन्ति अस्माकं विभागाध्यक्षाः आचार्याः गणेशईश्वरभट्टवर्याः। तेभ्यः इतोपि वस्तुतः तैः अधिकं कार्यं कर्तव्यं वर्तते, अतः तादृश अनुग्रहः एवमेव सामर्थ्यं सर्वं तत्र अस्मासु आयातु, तथा ते अपृण्यन्तु इति सम्प्रार्थ्य तेषां कृते धन्यवाद ज्ञापकं तत्र फलसमर्पणं कुर्वन्तु इति सर्वान्। एवमेव दूरात् समागताः भवन्तः सर्वेपि अत्यन्तं श्रद्धालवः। भवद्भ्यः अहं धन्यवादं तु अन्ते वक्ष्यामि, इदानीं स्वागतं वक्ष्यामि। पुनः अग्रे एव इदानीं प्रथमसत्रम् आरप्स्यते, तत्र डॉक्टर पी.आर. वासुदेवन वर्याः व्याख्यानं प्रदास्यन्ति इत्युक्त्वा इदं सत्रम् अत्रैव समाप्यते। अग्रिमसत्रं 5 निमेषानन्तरम् अनुवर्तते, अत्रैव अनुवर्तते। धन्यवादाः।